श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसुरामसंवत्सरस्य दक्षिणायणे हेमन्तऋतौ मार्गशीर्षमासे शुक्लपक्षे अद्य षष्ठ्यां तिथौ वासराद्वासरस्तु सौम्यवासरयुक्तायाम् अधिदिवसनक्षत्रे श्रवणनक्षत्रे अनुराधानक्षत्रे महानक्षत्रे वृश्चिकस्थिते श्रीसूर्ये मकरस्थिते चन्द्रे कर्कस्थिते देवगुरु मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि सत्सु वृद्धियोगे कौलवकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुषवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणं कार्यसिद्धं च पञ्चफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत्। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनः भवन्तु। सर्वे जनाः सुखिनः भवन्तु। ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಸುಬ್ರಹ್ಮಣ್ಯ ಚಂಪಾಷಷ್ಠಿಯ ಶುಭಾಶಯಗಳು. ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು.